सरस्वती नृत्यतु वाचि मे सदा। स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं दशमी कक्षायाः संस्कृतकक्षायां जुलै मासस्य द्वितीयदिनाङ्के 1921-द्विसहस्रतमे वर्षे शेमुषी पाठ्यपुस्तके व्यायामः सर्वदा पथ्यः इति पाठं पठन्तः स्मः। अद्यतनकक्षायां वयम् एतस्य पाठस्य अभ्यासं सम्पादयिष्यामः। तत्पूर्वं यथा प्रतिदिनं वयम् एकवारं श्लोकानाम् उच्चारणं करिष्यामः। शरीरायासजननं कर्म व्यायामसंज्ञितं तत्कृत्वा तु सुखं देहं विमृध्नीयात् समन्ततः। शरीरोपचयः कान्तिः गात्राणां सुविभक्तता दीप्ताग्नित्वमनालस्यं स्थिरत्वं लाघवं मृजा। श्रमक्लमपिपासोष्ण शीतादीनां सहिष्णुता आरोग्यं चापि परमं व्यायामादुपजायते। न चास्ति सदृशं तेन किञ्चित् स्थौल्यापकर्षणं न च व्यायामिनं मर्त्यं अर्द्रयन्त्यरयो बलात् न चैनं सहसाक्रम्य जरा समधिरोहति स्थिरीभवति मांसं च व्यायामाभिरतस्य च। व्यायामस्विन्न गात्रस्य पद्भ्यामुद्वर्तितस्य च व्याधयो नोपसर्पन्ति वैनतेयमिवोरगाः वयोरूपगुणैर्हीनम् अपि कुर्यात् सुदर्शनम्। व्यायामं कुर्वतो नित्यं विरुद्धमपि भोजनं विदग्धमविदग्धं वा निर्दोषं परिपच्यते। व्यायामो हि सदा पथ्यो बलिनां स्निग्धभोजिनां स च शीते वसन्ते च तेषां पथ्यतमस्मृतः। सर्वे श्रुतुष्वहरः पुंभिरात्महितैषिभिः बलस्यार्धेन कर्तव्यो व्यायामो हन्त्यतोऽन्यथा। हृदि स्थानस्थितो वायुः यदा वक्त्रं प्रपद्यते व्यायामं कुर्वतो जन्तोः तद्बलार्धस्य लक्षणम्। वयोबलशरीराणि देशकालाशनानि च समीक्ष्य कुर्यात् व्यायामम् अन्यथा रोगमाप्नुयात्। एवं 11 श्लोकेषु व्यायामः नाम किं, तस्य कानि प्रयोजनानि, तत् कदा कर्तव्यं, कथं कर्तव्यम् इत्यादिकं सर्वम् उक्तमस्ति। तदनन्तरम् अस्माभिः शब्दार्थाः ज्ञाताः सन्ति। पुनरेकवारं शब्दार्थान् पठामः। अहं केवलं शब्दार्थान् पठामि, तेन भवतां श्रवणाभ्यासः भवति। आयासः, विमृध्नीयात्, समन्ततः, अनन्तरम् उपचयः, कान्तिः, गात्रं, गात्रम् इस् वेरी इम्पार्टेण्ट्, गात्रं नाम शरीरं, सुविभक्तता, दीप्ताग्नित्वं नाम बुभुक्षा, पचनं, मृजा क्लीन्लीनेस्, क्लमः पिपासा उष्णः, स्थौल्यम् अपकर्षणम् अर्धयन्ति, अरयः नाम शत्रवः, आक्रम्य
जरा जरा नाम वार्धक्यं वृद्धता अभिरतस्य स्विन्नगात्रस्य पद्भ्यामुद्वर्तितस्य च वैनतेयः गरुडः उरगः सर्पः विदग्धं सुपक्वं परिपच्यते अहन् अहः नाम दिनं भवति एतदपि मुख्यमस्ति पथ्यम् अहरहः पुंभिः अशनानि अशनानि नाम भोजनम् इदानीम् अभ्यासं सम्पादयामः प्रथमः अभ्यासः अस्ति एकपदेन उत्तरं लिखताम् एकपदेन भवन्तः जानन्ति एव यथा भवन्तः अपठित अवबोधने एवं पठित अवबोधने प्रश्नानां क्रमः एवं भवति प्रथमम् एकपदेन उत्तरत तदनन्तरं पूर्णवाक्येन उत्तरत ततः परं यथा निर्देशम् उत्तरत इति भवति तस्मात् कारणात् इदानीं वयम् अभ्यासं कुर्मः प्रथमः अभ्यासः एकपदेन उत्तरत My dear students, let us discuss the exercises given in the textbook. First one, answer in one word. So you are going to write the board exams. Be careful, your answer should be appropriate one. प्रथमः प्रश्नः परमम् आरोग्यं कस्मात् उपजायते परमं नाम श्रेष्ठम् आरोग्यं from where do you get very good health उत्तरं व्यायामात् उत्तरं व्यायामात् कस्मात् इति पञ्चमी विभक्तौ अस्ति व्यायामात् इति उत्तरं लेखनीयं द्वितीयः प्रश्नः कस्य मांसं स्थिरीभवति कस्य मांसं स्थिरीभवति whose muscles will get strong fit stiff उत्तरं व्यायामाभिरतस्य कस्य इति षष्ठी विभक्ति भवद्भिः लेखनीयं व्यायामाभिरतस्य एकं पदं one word only this one is व्यायामाभिरतस्य तृतीयः प्रश्नः सदा कः पथ्यः what is always good व्यायामः उत्तरं व्यायामः चतुर्थः प्रश्नः पाठस्य एव नाम अस्ति व्यायामः सर्वदा पथ्यः इति व्यायामः इति उत्तरं लिखन्तु चतुर्थः प्रश्नः कैः पुंभिः सर्वेषु ऋतुषु व्यायामः कर्तव्यः एतत् कीदृशैः कैः पुंभिः नाम कीदृशैः पुंभिः सर्वेषु ऋतुषु व्यायामः कर्तव्यः पुंभिः इत्यस्य विशेषणं लेखनीयं भवद्भिः आत्महितैषिभिः आत्महितैषिभिः भवन्तः श्लोकं जानन्ति एव श्लोकं प्रदर्शयामि पुनरेकवारं भवतां कृते पुंभिरात्महितैषिभिः सर्वेषु ऋतुषु अहरहः पुंभिः leave it take it here आत्महितैषिभिः अत्र उत्तरमस्ति आत्महितैषिभिः इति भवद्भिः उत्तरं लेखनीयं कैः पुंभिः आत्महितैषिभिः पुंभिः इति उत्तरं लेखनीयं व्यायामस्विन्नगात्रस्य समीपं केन उपसर्पन्ति व्यायामस्विन्नगात्रस्य समीपं केन उपसर्पन्ति उत्तरं व्याधयः व्याधयो नोपसर्पन्ति वैनतेयमिवोरगाः इति श्लोकः अस्ति के नाम व्याधयः व्याधि इकारान्तशब्दः अस्ति व्याधिः व्याधि व्याधयः इति एवं व्याधयः नोपसर्पन्ति पुनरेकवारं सर्वेषां प्रश्नानाम् उत्तराणि वदामि एकपदेन उत्तरत परमम् आरोग्यं कस्मात् उपजायते उत्तरं व्यायामात् द्वितीयः प्रश्नः कस्य मांसं स्थिरीभवति उत्तरं व्यायामस्विन्नगात्रस्य अनन्तरं तृतीयः प्रश्नः सदा कः पथ्यः उत्तरं
व्यायामः। चतुर्थः प्रश्नः, कैः पुंभिः सर्वेषु ऋतुषु व्यायामः कर्तव्यः? उत्तरम् आत्महितैषिभिः। पञ्चमः प्रश्नः, व्यायामस्विन्नगात्रस्य समीपं केन उपसर्पन्ति? उत्तरं व्याधयः। व्याधयो नोपसर्पन्ति, जानन्ति एव भवन्तः। If you want the PDF of this lesson, please send me WhatsApp. Please request me through WhatsApp. I can send this PDF to you if you wish. Otherwise, you can download it from ePathshala. ePathshala CBSE website. There easily it is available. द्वितीयः अभ्यासः अस्ति, अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया लिखत। अत्र भवद्भिः सम्पूर्णवाक्यं लेखनीयं. Here you have to write complete sentence, not the one word. So you should know the difference between the questions which are you are answering one word and which you have to answer in complete sentence. द्वितीयः अभ्यासः, अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया पूर्णवाक्येन लिखत। पूर्णवाक्येन इति नास्ति, भवद्भिः पूर्णवाक्येन लेखनीयम्। प्रथमः प्रश्नः, कीदृशं कर्म व्यायामसंज्ञितं कथ्यते? कीदृशं कर्म व्यायामसंज्ञितं कथ्यते? उत्तरं शरीरायासजननं कर्म। पश्यन्तु, कर्म इत्यस्य विशेषणं शरीरायासजननं। भवन्तः प्रथमं श्लोकं जानन्ति खलु? शरीरायासजननं कर्म व्यायामसंज्ञितं कथ्यते। द्वितीयः प्रश्नः, व्यायामात् किम् उपजायते? व्यायामात् किम् उपजायते? I will take you to the shloka so you will understand it better. व्यायामात् किम् उपजायते? पश्यन्तु। शरीरायास, first question's answer is शरीरायास जननं कर्म व्यायाम संज्ञितम् इति अस्ति। द्वितीय प्रश्नस्य उत्तरं परमम् आरोग्यं, परमम् आरोग्यं व्यायामात् उपजायते। व्यायामात् उपजायते। स्पष्टमस्ति? तृतीयः प्रश्नः, जरा कस्य सकाशं सहसा न समधिरोहति? व्यायाम, जरा कस्य सकाशं सहसा न समधिरोहति? व्यायामस्विन्नगात्रस्याम्। अस्य उत्तरं पश्यामः। जरा समधिरोहति, जरा समधिरोहति, स्थिरीभवति मांसञ्च व्यायामाभिरतस्य च। कस्य? व्यायाम अभिरतस्य इति उत्तरं लेखनीयं। व्यायाम अभिरतस्य। स्पष्टं लिखन्तु। पुनरेकवारं कथयामि अहं। प्रश्नं पठित्वा उत्तरं वदामि। जरा कस्य सकाशं सहसा न समधिरोहति? जरा व्यायामाभिरतस्य सकाशं सहसा न समधिरोहति। कस्य विरुद्धमपि भोजनं परिपच्यते? कस्य विरुद्धमपि भोजनं परिपच्यते? पुनः प्रदर्शयामि। विरुद्धमपि भोजनं पश्यतु। व्यायामं कुर्वतो, लिखन्तु। व्यायामं कुर्वतो। कस्य इति? कुर्वतः इति षष्ठी विभक्तिरेव। अवगतम्? कस्य विरुद्धमपि भोजनं परिपच्यते? व्यायामं कुर्वतः विरुद्धमपि भोजनं परिपच्यते इति उत्तरं लेखनीयम्।
कियता बलेन व्यायामः कर्तव्यः बलस्यार्धेन कर्तव्यो इति अस्ति भवन्तः जानन्ति एव कियता बलेन अर्धेन बलेन व्यायामः कर्तव्यः अनन्तरम् अन्तिमषष्ठप्रश्नः अर्धबलस्य लक्षणं किम् अर्धबलस्य लक्षणं किम् भवन्तः जानन्ति एव तद्बलार्धस्य लक्षणं किमस्ति अर्धबलस्य लक्षणं यदा हृदि स्थितः वायुः मुखं प्रपद्यते वक्त्रं नाम मुखं दिस् इज वेरी वेरी इंपॉर्टेंट वर्ड इन शब्दार्थ आल्सो दे मे आस्क वक्त्रं नाम मुखं व्हेन हृदि स्थितः वायुः वक्त्रं प्रपद्यते तत् बलार्धस्य लक्षणम् अवगतम् अर्धबलस्य लक्षणं यदा हृदि स्थितः वायुः वक्त्रं प्रपद्यते तत् बलार्धस्य लक्षणम् इति लेखनीयम् स्पष्टं तृतीय अभ्यासः एवमस्ति पठामस्तावत् उदाहरणम् अनुसृत्य कोष्ठकगतेषु पदेषु तृतीया विभक्तिं प्रयुज्य रिक्तस्थानानि पूरयेत प्रथमं कोष्ठकगत शब्दस्य परिचयः आवश्यकः यू शुड नो द वर्ड प्रॉपर्ली which is given there then you should know whether it belongs to pullinga strilinga and napumsakalinga then only you can write it in tritiya vibhakti and vyayamah dash हीनमपि सुदर्शनं करोति गुणैः हीनमपि सुदर्शनं करोति dash व्यायामः कर्तव्यः बलस्यार्धेन उत्तरम् अस्ति बलस्यार्धेन व्यायामः कर्तव्यः डैश सदृशं किंचित् स्थौल्यापकर्षणं नास्ति उत्तरं व्यायामेन इति तृतीयं वाक्यं डैश विना जीवनं नास्ति विद्या सी हियर विद्या आकारान्त स्त्रीलिङ्ग अस्ति तस्मात् तृतीया विभक्तौ विद्यया विना जीवनं नास्ति चतुर्थं वाक्यं पश्यामः सः डैश खञ्जः अस्ति खञ्जः यस्य एकः पादः न भवति सः खञ्जः भवति चरणेन उत्तरम् अस्ति चरणेन सः चरणेन खञ्जः अस्ति पंचमवाक्यं सूपकारः डैश भोजनं जिघ्रति सूंघता है स्मेल्स so सूपकारः means cook smells through his nose नासिका आकारान्त स्त्रीलिङ्गे अस्ति नासिकया उत्तरं किमस्ति नासिकया पुनः वदामि बलार्धेन व्यायामेन विद्यया चरणेन नासिकया so khanja means kunta you know in Kannada we call kunta one who doesn't have single leg one who is having only one leg अनन्तराभ्यासं पश्यामः चतुर्थाभ्यासं स्थूलपदम् आधृत्य प्रश्ननिर्माणं कुरुत अतीव सुलभमस्ति शरीरस्य आयासजननं कर्म व्यायामः इति कथ्यते कस्य प्रश्ननिर्माणं कस्य आयासजननं कर्म व्यायामः इति कथ्यते many of you cultivated the habit of writing only the one word please give it up you should write in full sentence अरयः व्यायामिनं न अर्धयन्ति अरयः अरिहि अरि अरयः it is not एकवचनं it is बहुवचनं हरिहि हरि हरयः इतिवत् अरिहि अरि अरयः अरयः व्यायामिनं न अर्धयन्ति के व्यायामिनं न अर्धयन्ति आत्महितैषिभिः सर्वदा व्यायामः कर्तव्यः आत्महितैषिभिः गुरुणा गुरुभ्यां गुरुभिः तृतीया विभक्ति बहुवचनं तस्मात् कैः सर्वदा व्यायामः
कर्तव्यः इति प्रश्नं भवति। व्यायामं कुर्वतः विरुद्धं भोजनम् अपि परिपच्यते। अत्र विरुद्धं नपुंसकलिङ्गम् अस्ति, तस्मात् इवन् यू शुड सी इट इज द विशेषण ऑफ भोजन, सो दैट्स व्हाई व्यायामं कुर्वतः कीदृशं भोजनम् अपि परिपच्यते, यू शुड राइट कीदृशम्। अंतिमं वाक्यं गात्राणां सुविभक्तता व्यायामेन संभवति। गात्राणां, गात्रस्य गात्रयोः गात्राणां षष्ठी विभक्ति, कस्य कयोः केशां, केशां सुविभक्तता व्यायामेन संभवति। पुनः वदामि, शरीरस्य कस्य अरयः के आत्महितैषिभिः कैः विरुद्धं कीदृशं गात्राणां केशम्। एवम् अस्माभिः अद्य 4 अभ्यासाः सम्पादिताः। अग्रिमकक्षायाम् अनन्तराभ्यासान् पठिष्यामः। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादाः। गृहे एव तिष्ठन्तु, स्वस्थाः जीवन्तु।